विवेकानन्द ध्यानम् विवेकानन्दपुञ्चकम् ॐ विश्वाचार्यं जगदवन्द्यं विवेकानन्दरूपिणम् वीरेश्वरात् समोत्पन्नम् सप्तर्षीमण्डलागतम् ज्ञानभक्तिप्रदातारम् पद्माक्षगौरविग्रहम् ध्याये देवं ज्योतिपुञ्जं लोककल्याणकारिणम् परतत्वे सदालीनो रामकृष्णसमाग्रया यो धर्मस्थापनरतो वीरेशन्तमनमाम्यहम् वीरेशन्तमनमाम्यहम् आनी दृशेषु विवे च नित्यम् तस्मिन् समाधत्त इहा स्मलीलाय विवेकवैराज्ञ विशोद्धचित्तम् कवैराज्ञशोद्धचित्तम् यसौ विवेकी तमः योऽसौ विवेकी तमः नमामि विवे जानन्द नियमाग्नचित्तम् विवेकदा नैक विनोदशील विवेकभासकमनीयकान्ते विवेकभाषा विवेकभाषाकमनी अकान्तिं विवेकीनं सततं नममि विवेकीनं सततं नममितं च विज्ञानम् आधिश्रयाद्यं निरन्तरं चादि हीनम् सुखं सुरूपं प्रकरोति यस्य सुखं सुरूपं प्रकरोति यस्य आनन्द मूर्तिं तमह मनमि आनन्दमूर्तिं तमं नममि शूर्यो यथं हि तमो निहन्ति विष्णोर्जथा दुष्टजनाश्चिनाति तथैव यस्याखिलनेत्रलोभम् तथैव यस्याखिलनेत्र लोभम् रूपं त्रितापम् विमुखी करोति रूपं विमुखी करोति तं देशिकेन्द्रम् परमां पवित्रम् विश्वश्यपालम् मधुरां यतेन्द्र हिताय नृणां नरमूर्तिमहन्तं हिताय नीणां नरमूर्तिमहन्तं विवेक आनन्द महनमि विवेक आनन्द महानमामि नम श्रियतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तपोहारिणी स्वामिने तपोहारिणि गीता द्वितीय अध्याय छब्बीस के पंचाश सेकेंड चैप्टर श्लोक नंबर ट्वेंटी सिक्स टू फिफ्टी ओम पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन प्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुषन्दधामि भगवद्गीते भवद्वेषिणीम् वसुदेवाशु देवं देवम् कं शाणोरमर्दनम् देवके परमानन्दम् कृष्णम् वन्दे जगद्गुरुम् अथ द्वितीयोऽध्यायः श्रीभगवानुवाच अथ चैनम् नित्यजातम् नित्यम् तथापि त्वं महावाहो नैवं शोचेतुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचयितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्धानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति पेनम् वेद न चैव कश्चित् देहि नित्यम् अवद्धोऽयम् देहे सर्वस्य भारत तस्मत्सर्वाणि भूतानि न त्वं शोचेतुमर्हसि स्वधर्मम् अपि चावेक्ष न विकम्पेतुमर्हसि धर्माधियुद्धश्रे अन्यात् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखेन क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चित्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मम् कीर्तिञ्च हित्वा पापम् अवाप्स्यसि अकीर्तिञ्चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भावे चाकीर्तिर्मरणादतिरिच्यति भयाद्रणादुपरतं मन्सन्ति महारथा महारथाः बहुमतो भूत्वा जाशिलाघवम् अवाच्यवादंश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरम् नु हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भक्षसे तस्मादुत्तिष्ठ तस्मादुत्तिष्ठपुङ्क्तेय युद्धाय कृतनिश्चयः सुखदुःखे कृत्वा लाभलाभौ जया जयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता सङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्यायुक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणा सस्ति प्रत्यवायो न विद्यते सल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिर् एकेह कुरुनन्दन बहुशाखा ह्यनन्ताश्च बुद्धयोग्यवशायिनां यामिमं पुष्पितं वाचं प्रवदन्त्य विपश्चितः वेदवाद रतः पार्थ नान्यदस्तीति वादिनः कामात्मनः सर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानं तया पृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वनित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः स्वं प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर् मा ते सङ्गस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्य सिद्यो समो भूत्वा समत्वम योग उच्य दूर यवरम कर्म बुद्धिगानंजय बुद्ध शरणंवीच जहाति बुद्धियुक्त जहातीह उभेशुत दुष्कृते तस्माद् तस्मजुस्व योगः कर्मसु कौशलम् वशुदेवाश्रुतं देवं कंसचाणोरमर्दनम् देवकी परमानन्दम् कृष्णम् वन्दे जगद्गुरुम् मूकं करोति वाचालम् पङ्गुङ्गलङ्घायते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु जय जे के जय जय महामाय के जय जय स्वामी जी महाराज जी के जय जय रघुवीर शीतला गंगा माई के जय

ঈশ্বর বিবেক ভাস করো জয় জ শ্রী বিবেকানন্দ জীশ্বর বিবেক ভাস করো জয় শ্রী বিবেকানন্দ তরলোচন ইন্দ নিভন সুন্দর লোচন বিশ্বমানব চিবন্দ জয় বীরে বিবেক জয় জয় শ্রী বিবেকানন্দ প্রেম ঢলো ঢল কান্তি মালো প্রেম ঢলো ঢোলো কান্তি মালো গত তেগতি ত্যাগতিক্ষ তপস জল তেগতি তীক্ষ তপস জল চিত্তি রান জ বিবে কর্মভক্তি জ্ঞান ত্রিশ ধারণ কর্মভক্তি জ্ঞান ত্রিশ ধারণ ছেদন জীব মোহ বম্ভ ব্রহ্ম পায়ন নমনারায়ন ব্রহ্ম পারায়ন নমনারায়ন দেহি দেহি চরণা জয় বীরে বিবেক ভাস্বর জয় জয় শ্রী বিবেকানন্দ ইন্দনি নিভানন সুন্দর লোচন ইন্দনি নিভানন সুন্দর লোচন विश्वानव चीरवंद वीरेश्वर विवेक स्वरो जयोजाय श्री विवेकानंद जयोजाय श्री विवेकानंद जयो जो श्री विवेक ओम शांति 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 हरि ओम तत्सत् श्री राम कृष्ण परमस्तु